अथ एकोनत्रिंशोऽध्यायः। हरिः ओम् मा सामिद्धो अञ्जन् कृदरं मतीनां घृतमग्ने मधुमत्पिन्वमानः वाजिवहन् वाजिनं जातवेदो देवानां भक्षिप्रियमासदस्थम् घृतेनाञ्जन् सम्पदो देवयानन् व्रजानन् वाज्यप्येतु देवान्न अनुत्वा सप्ते प्रदिशः सचन्ताग्गुसुवधामस्मै यजमानाय धेहि ईड्यश्चासि भञ्जश्च भाजिन्नाशुश्चासि मेद्यश्च सप्ते अग्निष्ट्वा देवैर्वसुभिः सजोखाः प्रीतं भन्निं वहतु जातवेदाः स्तीर्णं बर्हिः सुष्टरीमा जुखाणोरुप्रेधुप्रथमानं पृथिव्यां देवे भिर्जुक्तमदितिः सजोखाः स्यो नं गृण्वाना सुविते दधातु एता उवः सुभगा विश्वरूपा विपक्षोभिः श्रयमाणा उदातैः ऋख्वाः सतीः कवखः शुम्भमानद्वारो देवीः सुप्रायणा भवन्तु अन्तरा मित्रा वरुणा चरन्ती मुखं जज्ञानामभिसंविदाने उखा सावग्गुसु हिरण्ये सुशिल्पे रेतसि अजो ना विहसादयामि प्रथमा वाग्गुसरथिना सुवर्णा देवौ पश्यन्तौ भुवनानि विश्वा अभिप्रयञ्चोदना वाम्मिमाना होतारा ज्योतिः प्रदिशादिशन्ता आदित्यैर्नो भारती वष्टु जज्ञग्गुः सरस्वती सह रुद्रैर्न आवीत इडो बहुदा वसुभिः सजोखा जज्ञन्नो देवीरमृते खुदत्त त्वष्टाभिरं देवकामं जजान त्वष्टुरर्भाजायत आशुरश्वः त्वष्टेदं विश्वं भुवनं जजान बहोः कर्तारमिह चक्षिहोदः अश्वो घृते नत्मन्या समग्ध उपदेवाँ ऋतुषः पाध एदु वनस्पतिर्देवलोकं प्रजानन्नग्निना हव्यास्वदितानि वक्षद प्रजापतेस्तपसा वावृधानः सद्यो जातो दधिखे जद्दमग्ने स्वाहा कृतेन हविखा पुरोगा जाहि सद्या हविरदन्तु देवाः जदक्रन्दः प्रथमं जायमान उद्यन् समुद्रादुतवा पुरीखाद श्येनस्य पक्षा हरिणस्य बाहु उपस्तुत्यं महि जातन्ते अर्भन्न जमेन दत्तन्त्रित एन मायुनगिन्द्र एणं प्रथमो अध्यतिष्ठद गन्धर्वो अस्य रशनामगृह्णात् सूरादश्वं बसवो निरतष्ट असि जमो अस्यादित्यो अर्भन्नसित्रितो गुज्जेन व्रतेन असि सोमेन समया विपृक्त आहुस्ते त्रीणि दिवि बन्धनानि त्रीणि त आहुर्दिवि बन्धनानि त्रिण्यप्सु त्रिण्यन्तः समुद्रे उदेवमे वरुणश्छन्स्यर्भन्यत्रा त आहुः परमञ्जनित्रम् इमा ते वाजिन्नवमार्जना नीमा शफानग्गुसनिदुर्निधाना अत्रा ते भद्रारशना अपश्यमृतस्य जा अभिरक्षन्ति गोपाः आत्मानन्ते मनसारादजानामवो दिवा पतयन्तं पतङ्गम् शिरो अपश्यं पथिभिः सुगे विररेणु बृजे हमानं पतत्री अत्रा ते रूपमुत्तमपश्यन् जिगीखमाणमिख आपदे गोः जदा ते मर्तो अनुभोगमान्नडादिग्रसिष्ठ ओखदीरजीगः अनुत्वा रथो अनुमृजो अर्भन्ननु गावोऽनुभगः कनीनाम् अनुव्रातासस्तव सख्यमीयुरनुदेवाममिरे वीर्जन्ते हिरण्यश्रेङ्गो यो अस्य पादा मनोजवा अवर इन्द्र आसीद देवा इदस्य हविरद्यमायन्यो अर्भन्तं प्रथमो अध्यतिष्ठद
ईर्मन्ता सह सिलिक मध्यमा सह सगुषूरणासो दिव्यासो अत्याह हगुसा इव श्रेणीषो जतन्ते जदाक्षे कुर्दिव्यमज्मम श्वाः तव शरीरं पत इष्ट्वर्भन्तव चित्तं भात इव द्रजीमन्न तव शृङ्गाणि विष्टिता पुत्रारण्ये कुजर्भुराणाचरन्ति उपप्रागच्छसनं वाज्यर्भादे वद्री च मनसादिध्यानः अजः पुरो नीयते नाभिरस्यानुपश्चात्कवयो जन्तिरेभाः उपप्रागात्परमञ्जत्सदस्थमर्भाँ अच्छापितरं मातरं च अद्यादेवञ्जुष्टतमो हि गम्या अधा शास्ते दाशुघे वर्जाणि समिद्धो अद्य मनुखो दूरोणे देवो देवान्यजसि जातवेदः आचव्वहमित्रमहश्चिकित्वन्त्वन्दूतः कविरसि प्रचेताः तनून पात्पधरेतस्य जानन्मध्वासमञ्जन् स्वदया सुजिह्व मन्मानिधीभिरुत जज्ञमृन्धन् देवत्रा चकरेणुज्जद्वरन्नः नराशगो सस्य महिमानमेखामुपस्तोखामजजतस्य जज्ञैः जे शुक्रतवः शुचयो धियन्धाः स्वदन्ति देवा उभयानि हव्या आजुह्वान ईड्यो वन्द्यश्चाह्यज्जग्ने वसुभिः सजोखाः त्वन्देवानामसि जह्वहोता स एनन्यक्षीखितो जजीयन्न प्राचीनं बर्हिः प्रदिशा पृथिव्याभ्यस्तोरस्या बृज्यते अग्रे अन्नम् विप्रधदे वितरं वरीयो देवेभ्यो अदितये स्यो नम् व्यतस्वतीरुर्विया विश्रयन्ताम्बतिभ्यो न जनयः शुम्भमानाः देवीर्द्वारो बृहतीर्विश्वमिन्वा देवेभ्यो भवद सुप्रायणाः आसुख्वयन्ती जजते उपाके उखासा नक्ता सदतान्नियो नौ दिव्ये जोखणे बृहती सुरुक्मे अधिश्रियगु शुक्रपिषन्दधाने दैव्या होतारा प्रथमा सुवाचा मीमाना जद्नं मनुखो जजध्यै प्रचोदयन्ता विदधे कुकारू प्राचीनं ज्योतिः प्रदिशा दिशन्ता आनो जद्नं भारती तूयमित्विडा मनुख्वदिह चेतयन्ती तिस्रो देवीर्बरेहिरे दग्गुस्यो नग्गु सरस्वती स्वपसः सदन्तु ज इमेद्या वा पृथिवी जनित्रीरूपैरपिग्गु षद्भुवनानि विश्वा तमदीय होत लिखितो जजीयान् देवन् द्रष्टारमिह जक्षिविद्वान् उपावसृजत्मन्यासमञ्जन् देवानां पाधरेतुधाहविग्गुहि वनस्पतिः शमिता देवो अग्निः स्वदन्तु हव्यं मधुनाघृतेन सद्यो जातो व्यमिमीत जज्ञमग्निर्देवानाम भवत्पुरोगाः अस्य होतुः प्रदिश्रेतस्य भाचि स्वाहा कृतगूहविरदन्तु देवाः केतुं क्रण्वन्न केतवे पेशो मृजा अपेशसे समुखद्भिरजा यथाः जीमूतस्येव भवति प्रतीकं जद्वर्मी जाति समदामुपस्थे अनाविद्धया तन्वा जयत्वगु सत्त्वाब्रह्मणो महिमापि प्रत्तु धन्वनागा धन्वनाजिञ्जयेम धन्वनातीव्राः समदो जयेम धनुः शत्रोरपकामं क्रणोति धन्वना सर्वाः प्रदिशो जयेम वक्ष्यन्ती वेदा गनी गन्ति कर्णं प्रियगुसखायं परिखस्वजाना जोखे वशिङ्क्ते वितताधिधन्वञ्ज्या इयगुसमने पारयन्ति ते आचरन्ति समने वजोघा मातेव पुत्रं बिभ्रेतामुपस्थे
अपशत्रून् विध्यताग्गु संवेदाने आर्त्नी इमे विक्पुरन्ति अमित्रन्न बव्वीनां पिता बहुरसिय पुत्रश्चाग्रणोति समनावगत्य इखो देहि संकाः प्रेतनाश्च सर्वाः पृष्ठे निनद्धो जयति प्रसूदाः रथे तिष्ठन्नय दिभाजिनः पुरो यत्र यत्र कामयते सुखारथिः अभीषूनां महिमानं पनायतमनः पश्चादनुयच्छन्ति रश्मयः तीव्रन् घोघन् गृण्वते बृहपाणयोश्वारथेभिः सह वाजयन्तः अवक्रामन्तः प्रपदैरमित्रान् क्षिणन्ति शत्रुं रनपव्ययन्तः रथवाहनगूहवीरस्य नाम चत्रायुधन्निहितमस्य ब्रह्म ततरारथमुपशग्मग्गु सदेम विश्वाहव्ययग्गु सुमनस्य मानाः स्वादुखग्गु सदः पितरोभयोधाः कृच्छ्रिश्रितः शक्तिवन्तो गभीराः चित्रसेना इकुबला अमृद्राः सतो वीरा उरवो व्रातसाहाः ब्रह्मणा सह पितरः सोम्या सह शिवेनोद्या वा पृथिवी अनेहसा पूखा नः पातु दुरिता धृता वृधो रक्षामा किर्णो अघशगुस ईषत सुपर्णं वस्ते मृगो अस्यादन्तो गोभिः सन्नद्धा पतति प्रसूता जतरा नरः सञ्च विचद्रवन्ति ततरास्मभ्यमिघवः शर्म जग्गूसन्न रेजीते परिवृङ्धिनोष्मा भवतु नस्तनुः सोमो अधिब्रवीतु नोदितिः शर्म जच्छदो आजङ्घन्ति सन्वेखञ्जघनाँ उपजिघ्नदे अश्वाजनिप्रचेतसोऽश्वान्समत्सुचोदय अहिरिव भोगैः प्रज्येति बाहुञ्ज्याया हेतिं परिबाधमानः हस्तग्नो विश्वाभयुनान् विद्वान् पुमान् पुमग्गु संपरिपातु विश्वतः वनस्पते वीड्वङ्गो हि भूया अस्मत्सखा प्रतरणः सुवीरः गोभिः सन्नद्धो असि वीडयस्वास्थाता ते जयतु जेत्वानि दिवः पृथिव्याः प्रजोज उद्भृतं वनस्पतिभ्यः प्रजाभृतग्गु सहः अपामुज्मानं परिगोभिरावृतमिन्द्रस्य वज्रग्गु हविखारथञ्जज इन्द्रस्य वज्रो मरुतामनीकं मित्रस्य गर्भो वरुणस्य नाभिः सेमन्नो हव्यदातिञ्जुखाणो देवरथप्रति हव्याग्रेभाय उपश्वासय पृथिवीमुतदियं पुत्रा ते मनुतं विष्ठितं जगद सदुन्दुभे सजूरिन्द्रेण देवैर्दूराद्दवीयो अपसेधशत्रून्न आक्रन्दय बलमोजो न आधानिष्टनिः दुरिता बाधमानः अपप्रोधदुन्दुभे दुच्छुना इद इन्द्रस्य मुष्टिरासि भीडयस्व आमूरज प्रत्यावर्तयेमाः केतुमद्दुन्दुभिर्भावदीति समश्वपर्णाश्चरन्ति नो नरोऽस्माकमिन्द्ररथिनो जयन्तु आग्नेयः कृष्णग्रीवः सारस्वती मेघी बभ्रुः सौम्यः औष्णः श्यामः क्षितिपृष्ठो बारेहस्पत्यः शिल्पो वैश्वदेव ऐन्द्रो ऋणो मारुतः कल्माघ ऐन्द्राग्नः सगूहितो धोरामः सावित्रो वारुणः कृष्ण एकशितिपात्रित्वः अग्नये नीकवते रोहितञ्जिरनड्वानदो रामौ सावित्रौ पौष्णौ रजतनाभि वैश्वदेवौ पिशङ्गौ तु परौ मारुतः कल्माघ अग्नेयः कृष्णोजः सारस्वती मेखी वरुणः पेत्वः
अग्नये गायत्राय त्रिव्रतेराधन्तरायाष्टाकपाल इन्द्राय त्रैष्टुभाय पञ्चदशा यबारेहतायैकादशकपालो विश्वेभ्यो देवेभ्यो जागतेभ्यः सप्तदशेभ्यो वैरूपेभ्यो द्वादशकपालो मित्रावरुणाभ्यामानुष्टुभाभ्या मेकविगूषाभ्यां वैराजाभ्यां पयस्या बृहस्पतये पङ्क्ताय तृणवाय शक्वरा यचरुः सवित्र औष्णिहाय त्रयस्त्रिगूषाय रैवताय द्वादशकपालः प्राजा पतयश्चरुरादित्यै विष्णुपत्न्यै चरुरग्नये वैश्वा नराय द्वादशकपालो नुमत्या अष्टाकपालः हरिः ॐ देवसवितः।